नमो नमः। भवतां सर्वेषां स्वागतं सुप्रभातं च। अद्य अयोध्याकाण्डस्य प्रथमसर्गः। गतवर्गे सप्तसप्ततितमः सर्गः। तस्मिन् दशरथागमे नागरिकाणाम् आनन्दवर्णनं, भरतशत्रुघ्नयोः मातुलस्य युधाजितः नगरे गमनं, केकय नगरम् तदासीत्। इदानीम् अयोध्याकाण्डे आरभ्य पठामः। तस्मात् पूर्वं मङ्गलश्लोकः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहैः। ॐ शान्तिः शान्तिः शान्तिः। ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनं च प्रणमामि पुनः पुनः। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने। सुप्रभाता निशा राम पूर्वा संध्या प्रवर्तते उत्तिष्ठोत्तिष्ठ भद्रं ते गमनायाभिरोचया। कौसल्या सुप्रजा राम पूर्वा संध्या प्रवर्तते उत्तिष्ठ नरशार्दूल कर्तव्यं दैवमान्निकम्। उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वज उत्तिष्ठ कमलाकान्त त्रैलोक्यं मङ्गलं कुरु। अकर्दममिदं तीर्थं भरद्वाज निशामय रमणीयं प्रसन्नाम्बु सन्मनुष्यमनो यथा। मा निषाद प्रतिष्ठां त्वमगमः शाश्वती समाः यत्क्रौञ्चमिथुनादेकम् अवधीः काममोहितम् न ते वागनृता काव्ये काचिदत्र भविष्यति कुरु रामकथां पुण्यां श्लोकबद्धां मनोरमाम् स्थास्यन्ति गिरयः यावत् सरितश्च महीतले रामायणकथा तावत् लोकेषु प्रचरिष्यति रामस्य च कथा यावत् त्वत्कृता प्रचरिष्यति तावदूर्ध्वम् अधश्च त्वं मल्लोकेषु निवत्स्यसि सूर्यस्यापि भवेत् सूर्यो ह्यग्निरग्निः प्रभोः प्रभुः श्रिया श्रीश्च भवेदग्र्या कीर्त्याः कीर्तिः क्षमा क्षमा दैवतं दैवतानां च भूतानां भूतसत्तमः तस्य के ह्यगुणा देवी वने वाप्यथवा पुरे। अत्र अयोध्याकाण्डं प्रथमसर्गः वर्तते। भवन्तः स्मरन्ति एव बालकाण्डे सप्तसप्ततितमे सर्गे किम् अभवत्। तत्र यदा ते विवाहं कृत्वा स्वयंवरे तत्र जनकमहाराजस्य नगरे मिथिलानगरे तदनन्तरं ते पुनः अयोध्यानगरं प्रति आगतवन्तः सर्वे भ्रातरः रामलक्ष्मणभरतशत्रुघ्नाः। तदानीं किम् अभवत्, ते मुदिताः सर्वाः, ताः अपि इत्युक्ते वध्वः नूतनवध्वः ते अपि भर्तृभिः मुदिताः रहाः कृतदाराः इत्युक्ते विवाहसम्पन्नाः इति सर्वे कृतास्त्राश्च सधनाः एते सर्वे अपि ते नरर्षभाः इत्युक्ते पितरं वर्तयन्ति शुश्रूषमाणाः नरर्षभाः नराणां श्रेष्ठः चत्वारः भ्रातरः पितरं सम्यक् सेवां कुर्वन्ति इति आसीत्। परन्तु तदनन्तरं किम् अभवत्, कस्यचित् तु अथ कालस्य इत्युक्ते किञ्चित् कालस्य अनन्तरं कस्यचित् तु अथ कस्यचित् त्वथ कालस्य अथ इत्युक्ते सो आफ्टर् सम् टैम् तादृश एक्स्प्रेशन् भवति अत्र अथ। कस्यचित् तु अथ कालस्य राजा दशरथः सुतं भरतं किम् अवदत्, हे भरत कैकेयीपुत्रम् अब्रवीत्, कैकेयीपुत्रं भरतम् अब्रवीत् रघुनन्दनः नाम दशरथः किं वदति, अयं केकयराजस्य पुत्रः वसति पुत्रका
अत्र आगतवान् किल भवतः मातुलः इति वदति। मातुलः एव भरतस्य मातुलः एव केकयराजस्य पुत्रः। केकयराजस्य पुत्री कैकेयी किल। अतः कैकेय्याः भ्राता एषः। तस्य नाम युधाजित्। अयं केकयराजस्य पुत्रः वसति पुत्रका अत्र वसति किल अस्मासु। यदा स्वयंवरे अपि अत्र आगतवान् भरतं प्रियं भरतः इत्युक्ते प्रियः अस्ति तस्य मातुलस्य। अतः आगतवान्। किमर्थम् आगतवान्? त्वां नेतुम् आगतः। त्वां नयति इति अर्थः। कुत्र नयति? कैकेयी राज्यं प्रति। किमर्थम् इत्युक्ते प्रियकारणं, बन्धुत्वं तथैव भवति। आगत्य प्रियं जनं नेतुम् आगच्छन्ति किल। अतः सः युधाजित् मातुलः तव। अत्र सर्वं स्पष्टमस्ति। एतत् पूर्वं वयं पठितवन्तः। पुनस्मरणार्थम् अहं किञ्चित् अत्र दर्शयामि। त्वां नेतुम् आगतः वीरः युधाजित् मातुलः तव। श्रुत्वा दशरथस्य एतत् भरतः कैकेयीसुतः। अत्र स्पष्टमस्ति भरतः कैकेयीसुतः एतत् श्रुत्वा दशरथस्य एतत् वाक्यं दशरथस्य एतत् भरतः वाक्यं श्रुत्वा किं कृतवान्? गमनाय अभिक्राम्यति। अभिक्राम्यति एव अभिचक्राम लिट् लकारः। गमनाय इत्युक्ते प्रस्थापनाय प्रस्थानाय प्रस्थानं करोति। गमनाय अभिचक्राम शत्रुघ्नसहितस्तदा। प्रस्थानं प्रोषितम् एतत् सर्वम् उषित्वा तत्र उषित्वा अथवा तत्र वस्तुं गच्छति निवसितुं तत्र कैकेयी राज्ये। गमनाय अभिचक्राम केन सहितः गतवान् भरतः इत्युक्ते शत्रुघ्नसहितः। शत्रुघ्नेन सहितः समासपदं शत्रुघ्नसहितः। तदा भरतः गमनाय अभिक्राम्यति इत्युक्ते गमनाय गच्छति गच्छन् अस्ति इति अर्थः। गमनाय अभिक्राम्यति इत्युक्ते गच्छन् अस्ति तदानीम्। आपृच्छ्य पितरं गमनात् पूर्वम् अनुज्ञां प्राप्नोति किल। आपृच्छति भवन्तः स्मरन्ति आपृच्छति इति क्रियापदम्। आपृच्छति इत्युक्ते गमनात् पूर्वं यत् किमपि वदन्ति बन्धुजनान् प्रियजनान् उक्त्वा गच्छन्ति किल। यत् ते वदन्ति तत् सर्वं परस्परम् आलिङ्गनं वा अथवा अनुज्ञां वा अथवा आशीर्वादं वा अथवा नमस्कारं वा किमपि तत् भिन्नबन्धुषु भिन्नरूपं भवति। तत्सर्वम् आपृच्छति इति क्रियापदमस्ति। कम् आपृच्छति भरतः? पितरं शूरः भरतः शूरः पितरम् आपृच्छ्य रामम् अपि। रामं च अक्लिष्टकारिणं रामम् अपि आपृच्छ्य पुनः मातॄश्चापि। मातॄः इत्युक्ते कौसल्या कैकेयी सुमित्रा इति मातॄः। नरश्रेष्ठः शत्रुघ्नसहितः ययौ। ययौ इत्युक्ते याति लिट् लकारः। याति गच्छति स्म। याति स्म गच्छति स्म इत्युक्ते अगच्छत् ययौ। युधाजित् प्राप्य भरतं सशत्रुघ्नं प्रहर्षितः। आनन्दः। युधाजित् भरतं प्राप्य प्रहर्षितः आनन्दम् अनुभवति स्म। स्वपुरं प्राविशत् वीरः पिता तस्य तुतोषः। गते च भरते रामो लक्ष्मणश्च महाबलः। एवम् इदानीं भरतः तत्र गतवान् किल। कैकेयीराज्यं गतवान् किल। वाल्मीकिः इदानीं किं वर्णयति? यदा भरतः तत्र गच्छति रामः लक्ष्मणः पितरं देवसङ्काशं कथं ते सेवां कुर्वन्ति पूजयामासुः। तदा पितुराज्ञां पुरस्कृत्य पौरकार्याणि सर्वशः कथं करोति रामः। सर्वाणि कार्याणि प्रियाणि च हितानि च इति अस्ति। अत्र बहु सुन्दरमस्ति एतत्।
कदाचिदपि प्रियं कार्यं हितं कार्यम् उभयमपि कर्तुं बहु कष्टं भवति। यदा यदा प्रियं कार्यं करोति जनः तदा तदा कदाचित् हितं न भवति। किमर्थमित्युक्ते अत्यन्तं प्रियमेव भवति। यदा यदा हितं कार्यं करोति जनः तदा किं भवति? हितं सर्वदा प्रियं न भवति, अप्रियमेव भवति हितं। यत् अस्माकं हितं भवति तत् अतीव प्रियं न भवति। केवलं रामः एव तथा कर्तुं शक्नोति, यत्र प्रियमपि भवति, हितमपि भवति। अतः एव श्रेष्ठः सः रामः। अन्येषां तथा कर्तुं न शक्यते। बहु सूक्ष्मरहस्यानि बहूनि सन्ति अत्र रामायणे किमस्ति। मातृभ्यः मातृकार्याणि तासामपि मातृकार्याणि कृत्वा परमयन्त्रितः अतीव डिसिप्लिन् इति परमयन्त्रितः इति एक्स्ट्रीम्लि डिसिप्लिन्ड् यन्त्रितः आत्मवान् प्रग्रहवान् नियतात्मा परमयन्त्रितः these are the words used for you know for that precision and excellence and what to do, what not to do. So Paramayantrita, it's just beautiful this to understand each of these words. Paramayantritaha gurunam gurukaryani kale kale anuvekshata evam dasharatah pritah brahmanaha nagamasatha ramasya शीलवृत्तेन सर्वे विषयवासिनः तेषाम् अतियशां लोके रामः सत्यपराक्रमः कथं लोके सत्यपराक्रमः इत्युक्ते यथा भूतानां जीवानां सर्वेषामपि स्वयंभूः ब्रह्मा यत् तथैव बभूव बभूव भवति पदस्य लिट्लकारः तथा रामः भवति सर्वेषां भूतानां गुणवत्तरः गुणेषु उत्तमोत्तमः रामश्च सीतया सार्धं विहरति बहून् ऋतून् इत्युक्ते आनन्देन सीतया सार्धं पत्न्या सह विहरति बहून् ऋतून् इति शरत् ऋतु एतत् मनस्वी तद्गतमनाः तस्याः हृदि समर्पितः प्रिया तु सीता रामस्य दाराः पितृकृता इति गुणात् रूपगुणात् चापि प्रीतिः भूयः अभिवर्धते सीता अपि तथैव प्रिया आसीत् रामस्य रामः अपि सीतायाः प्रियः आसीत् इति अस्ति तस्याश्च भर्ता द्विगुणं हृदये परिवर्तते यदा यदा रामः सीतां प्रियामिति मन्यते ततोपि भर्ता द्विगुणं हृदये परिवर्तते इति तस्याश्चापि सीतायाः अपि एवं परस्परं ते तत्र आनन्देन विहरति इति अस्ति अन्तर्गतमपि व्यक्तम् आख्याति हृदयं हृदा तस्य भूयो विशेषेण मैथिली जनकात्मजा देवताभिः एतत् वयं दृष्टवन्तः पूर्वं तया स राजर्षिसुतः अभिकामया एवम् अतीव रामः शुशुभे मुदान्वितः विभुः श्रिया विष्णुरिव अमरेश्वरः यथा विष्णुः लक्ष्म्या प्रकाशते मुदान्वितः शुशुभे शुशुभे इत्युक्ते विरोचते विरोचते इत्युक्ते प्रकाशते अतीव रामः प्रकाशते एवम् आसीत् बालकाण्डे समाप्तं तत् सप्तसप्ततितमः सर्गः समाप्तः आसीत् इदानीम् अयोध्याकाण्डम् अत्र आरभ्य वयम् अद्य पठामः इदानीं पश्यतु वाल्मीकि कथं वर्णनं करोति यदा भरतः कैकेयीराज्यं गच्छति तत्र रामः लक्ष्मणः कथं दशरथस्य सेवां कुर्वन्ति पुनः राम सीता तौ तयोः बहून् ऋतून् विहारम् अपि वर्णयति वाल्मीकि बहूनां ऋतूनां विहारः तयोः वर्णयति विहारमपि वर्णयति वाल्मीकिः इदानीं किं वर्णयति वाल्मीकि इदानीं पश्यामः अत्र अस्तु संक्षेपतः अत्र वर्तते किं वर्णयति वाल्मीकि इति अत्र वर्तते प्रथमसर्गे श्रीरामचन्द्रस्य गुणानुवादकथनं गुण उत्तमोत्तमगुणानां कथनं भवति अत्र मयि जीवति रामम् अभिषिक्तं कदा द्रक्ष्यामि इति दशरथ मनोव्यापारवृत्तिः एतदस्ति अत्र चिन्तयति
यदा अहं जीवामि तथा रामस्य अभिषेकं भवति वा न वा, तत् महान् आनन्दः मम भवति किल। मयि जीवते रामम् अभिषिक्तं कदा द्रक्ष्यामि इति दशरथस्य मनोचिन्तनं भवति। तदेव मनोव्यापार प्रवृत्तिः इति अस्ति। तत् वयं पठामः अत्र अयोध्याकाण्डम्। गच्छता मातुलकुलं भरतेन तदा नघः, शत्रुघ्नो नित्यशत्रुघ्नः नीतः प्रीतिपुरस्कृतः, स तत्र न्यवसन् भ्रात्रा सह सत्कारः सत्कृतः। मातुलेन अश्वपतिना पुत्रस्नेहेन लालितः। अत्र पश्यन्तु, भरतेन गच्छन् भरतः किल, मातुलकुलम् इत्युक्ते मातुलस्य गृहं प्रति, कैकेयी राज्यं प्रति गच्छन् भरतः। गच्छन् तृतीया विभक्ति किमस्ति, गच्छता भरतेन तदा शत्रुघ्नः अपि, भरतेन शत्रुघ्नः नीतः इत्युक्ते भरतः शत्रुघ्नं नयति, कैकेयी राज्यं प्रति नयति। कथं नयति, प्रीतिपुरस्कृतः। प्रीति अस्ति किल, यथा रामस्य लक्ष्मणः अतीव प्रियम् अस्ति, लक्ष्मणेन विना रामः जीवितुमपि कष्टं भवति प्रियकारणात्, तथैव भरतः अपि तथैव अस्ति। शत्रुघ्नं विना सः अपि मित्रम् आप्तं बन्धुं प्रियम् इव, तदर्थं तं भरतेन नीतः शत्रुघ्नः, नित्यशत्रुघ्नः। सः नित्यं शत्रुं मारयति, विनाशयति इति शत्रुघ्नः। प्रीतिपुरस्कृतः, किमर्थम् इत्युक्ते तत्र प्रीतिः एव कारणं, प्रीतिपुरस्कृतः। यदा प्रीतिः अत्यन्तं कारणं भवति, एवमेव कार्यं भवति किल। स तत्र न्यवसन् भ्रात्रा सह, सः तत्र निवसति, कुत्र, कैकेयी राज्ये। सत्कार सत्कृतः, सत्कारेण सम्यक् सत्कृतः, सः मातुलेन अश्वपतिना सत्कारं प्राप्नोति। किमर्थं मातुलेन सत्कारं प्राप्नोति इत्युक्ते तत्र पुत्रस्नेहः भवति किल, पुत्रस्नेहेन लालितः। अतीव तादृश पुत्रे यथा स्नेहः भवति, प्रियं भवति, तथैव तेन कारणेन लालितः भवति सः शत्रुघ्नः अपि भरतेन सह। तत्रापि तेन भरतः अपि लालितः। तत्रापि निवसन्तौ तौ तर्प्यमाणौ च कामतः भ्रातरौ स्मरतां वीरौ वृद्धं दशरथं नृपम्। तत्रापि निवसन्तौ तौ तृप्तिं प्राप्नुवन्तौ किल, प्राप्तवन्तौ किल ते तृप्तिम्, अतः एव तर्प्यमाणौ। तर्प्य इत्युक्ते तृप्ति, तर्प्यते इत्युक्ते तृप्तिं ते प्राप्नुवन्ति। तप्यमाणौ च कामतः, यथेष्टं ते तत्र निवसतः तृप्तिमपि आनन्दमपि ते प्राप्त। किमर्थम् इत्युक्ते यत् यत् इच्छति तत् तत्र प्राप्यते। पुनः न केवलं तथा सन्तोषेण जीवतः, परन्तु पितुः स्मरणमपि ते कुरुतः इति अस्ति अत्र। भ्रातरौ स्मरतां वीरौ वृद्धं दशरथं नृपम्। तत्र गत्वा अपि दशरथं किञ्चित् स्मरतः उभौ इति। राजा अपि दशरथः अपि तौ महातेजाः सस्मार इत्युक्ते स्मरति। प्रोषितौ सुतौ, प्रोषितौ इत्युक्ते प्रस्थितौ, प्रस्थानम् उषितौ, तत्र निवासं प्रोषितौ सुतौ, उभौ भरतशत्रुघ्नौ महेन्द्रवरुण उपमौ। भरतशत्रुघ्न कथमस्ति चेत् महेन्द्र, इन्द्रः वरुणः यत्र यथा वीराः वीरौ तथैव समानौ, इन्द्रवरुण उपमौ इत्युक्ते समौ, इन्द्र महेन्द्र वरुण समौ, महेन्द्र वर्ण सन्निभौ उपमौ इति अत्र वर्णनं। सर्वे एव तस्य इष्टाः चत्वारः पुरुषशबाः।
तस्य इत्युक्ते दशरथस्य। सर्वे एव चत्वारः भ्रातरः पुरुषशबाः सर्वे एव इष्टाः किल दशरथस्य। कथम् इत्युक्ते यथा स्वशरीरात् निर्वृत्त चत्वारः इव बाहवः, यथा स्वशरीरात् चत्वारः बाहवः निर्वृत्ताः भवन्ति तथा प्रियमेव भवति किल। यथा स्वशरीरस्य प्रियं भवति तथैव मम अङ्गभूतं प्रियम् इति तेषामपि, इत्युक्ते भ्रातॄणां चतुर्णामपि मध्ये तेषामपि रामः अतीव पितुः रतिकरः, इत्युक्ते आनन्दं जनयति। अतीव अधिकं पितुः आनन्दं संजनयति रामः, अथवा रतिकरः। स्वयं भूरिव भूतानां बभूव गुणवत्तरः। न केवलं तत्, यथा ब्रह्मा भूतानां गुणवत्तरः भवति अथैव रक्षणार्थमपि सर्वेषामपि भूतानां तथा रामः स्वयं भूरिव इति। स हि देवैः उदीर्णस्य रावणस्य वधार्तिभिः आर्तितः मानुषे लोके जज्ञे विष्णुः सनातनः। स हि रामः विष्णुः एव साक्षात् तत्र लोके मानुषे लोके जननं प्राप्नोति इति कारणात् मानुषे लोके जज्ञे जायते इति लिट् लकारः जज्ञे। विष्णुः सनातनः एव साक्षात् विष्णुः एव। किमर्थम् इत्युक्ते देवैः अर्तितः विष्णुः, देवैः प्रार्थितः। किं प्रार्थितः? रावणस्य वधार्तिभिः देवैः रावणस्य वधं कथम् इति चिन्तयित्वा प्रार्थनां कृत्वा, अतः एव देवैः रावणस्य वधार्तिभिः। कीदृशस्य रावणस्य? उदीर्णस्य। उदीर्णस्य इत्युक्ते दर्प अहङ्कारेण वर्धितः सः। यदा दर्प अहङ्कारः वर्धते तदा रामस्य कारणात् विनाशः भवति, रावणस्य विनाशः भवति इति सारांशः। अतः सः गुणवत्तरः। कौसल्या शुशुभे, शोभते, शोभते इति पदस्य लिट् लकार शुशुभे। कौसल्या शोभते तेन पुत्रेण अमित तेजसा। यथा, कथं शोभते कौसल्या? यथा श्रेष्ठेन देवानां, श्रेष्ठः कः? देवानां श्रेष्ठः इन्द्रः। यथा इन्द्रेण अदितिः, अदितिः इत्युक्ते इन्द्रस्य माता, अदितिः वज्रपाणिना, वज्रपाणिना इन्द्रेण यथा अदितिः माता शोभते वीरेण, तथा रामेण वीरेण अपि पुत्रेण अमित तेजसा, अमित शक्तिमान्, शक्तिमता तेजसा वीरेण, अमित वीरेण कौसल्या शोभते इति एतत् वाक्यमस्ति। सहि इत्युक्ते सः रामः हि रूप उपपन्नः, रूपेण संपन्नः, उपपन्नः, वीर्यवान् अनसूयकः, वीर्यवान् अनसूयकः, असूयारहितः। वीर्यवान् भवन्तः जानन्ति किल, अमिततेजः एव वीर्यवान्, अमिततेजः। भूमौ अनुपमः, भूमौ तस्य समः कश्चित् अस्ति वा इत्युक्ते अतीव वीर्येण सः श्रेष्ठः रामः। भूमौ अनुपमः, अनपैरेलल्ड इस् अनुपमः इत्युक्ते तत्र अतिशय उक्तिः। सूनुः गुणैः दशरथोपमः, पुत्रः दशरथस्य पुत्रः गुणैः तु दशरथः समानः एव इति, अतीव उत्तमोत्तमगुणः तस्यापि। स च रामः नित्यं
प्रशान्तात्मा प्रशान्तात्मा सुन्दरम् एतत् वर्णनमस्ति इदानीम् एकैकस्य पदस्य वर्णनम् अत्र वाल्मीकेः भक्तिः इदानीं भवन्तः पश्यन्ति यदा पुरुषोत्तमस्य भक्तिः भवति इदानीं कथं वयमपि आचरामः अस्माकमपि यदा भक्तिः भवति आत्मनि अपि अस्माकं भक्तिः भवति तदा एतादृश अस्माकमपि गुणाः भवन्ति कथमिति चेत् प्रशान्तात्मा प्रथमगुणः मृदुपूर्वं च भाषते मृदुवचनानि एव वदामः वयमपि यदा भक्तिः भवति अस्माकं तथा रामः अपि तथैव उच्यमानोऽपि परुषं नोत्तरं प्रतिपद्यते कश्चित् परुषं वदति चेत् झटिति उत्तरं न वदति न उत्तरं प्रतिपद्यते उच्यमानोऽपि परुषं वदति चेत् अपि कदाचित् अथवा कथंचित् उपकारेण कृतेन अन्यस्मिन् पुस्तके कथंचित् अस्ति कदाचित् अथवा कथंचित् उपकारेण कृतेन एकेन तुष्यति एकम् उपकारं करोति चेत् कश्चित् जनः कदाचित् तदेव स्मृत्वा अतीव तुष्यति श्रीरामः न स्मरति अपकाराणां शतमपि आत्मवत्तया यदि शतानि अपकाराणि करोति चेदपि एकम् उपकारं करोति चेत् सः तदेव स्मरति आनन्दं प्राप्नोति अवगच्छन्ति भवन्तः सर्वे एतत् अस्माकं जीवने वयं बहुवारं पश्यामः बन्धुजनाः ते किं कुर्वन्ति शतानि उपकाराणि करोति चेत् अपि ते विस्मरन्ति एकम् अपकारं करोति चेत् वैरं क्रोधं प्राप्नोति किल अत्र विरुद्धमस्ति अत्र इत्युक्ते बहूनि अपकाराणि करोति चेत् अपि विस्मरति सः एकम् उपकारं चेत् अपि तदेव स्मरति एतादृशगुणः आहा अतीव सुन्दरमस्ति एतत् श्लोकं कदाचित् कथंचित् उपकारेण कृतेन एकेन तुष्यति न स्मरति अपकाराणां शतमपि किमर्थं चेत् आत्मवत्तया आत्मवत्ता इत्युक्ते महात्मा किं करोति सर्वभूतात्मा भूतात्मा सर्वभूतानि अपि मम आत्मस्वरूपमेव इति चिन्तयित्वा तत्र न असूयति न द्वेष्टि न अपकारं न दोषं पश्यति दोषम् अपकारं न पश्यति चेत् अनसूयकः भवति किल अतः आत्मवान् जितक्रोधः अत्र स्पष्टं करोति आत्मवान् इत्युक्ते किम् अत्र अर्थः अस्ति आत्मवत्तया इत्युक्ते यदा यदा आत्मवान् भवति कश्चन जनः तदा किं भवति चेत् क्षमागुणम् अतीव अधिकं भवति क्षमागुणं यदा क्षमागुणम् अधिकं भवति तदा अपकाराणां शतमपि न स्मरति एव एकेन उपकारेण अतीव तुष्यति इति एतत् अस्मिन् अध्याये एतादृश सुन्दरवर्णनमस्ति रामस्य गुणानां शीलवृद्धैः ज्ञानवृद्धैः वयोवृद्धैश्च सज्जनैः कथयन् उपविशति आस्ते इत्युक्ते कथयन् आस्त वै नित्यम् अस्त्रयोग्यान्तरेष्वपि इत्युक्ते क्षत्रियाणां निरन्तरम् अस्त्र अभ्यासः भवति बाल्यकाले यौवनकाले यदा यदा वर्धन्ते तेषां नित्यम् अस्त्र अभ्यासः भवति मध्ये मध्ये यदा यदा विरामः भवति तदा नित्यम् अस्त्रयोग्य अन्तरेषु इत्युक्ते मध्ये मध्ये यदा विरामः भवति तदा किं ते कुर्वन्ति इत्युक्ते किं रामः करोति चेत् सर्वदा सज्जनैः सह कथयन् उपविशति आस्ते इत्युक्ते उपविशति लङ्लकारः भूतकालस्य कथयन्
भवति कीदृशैः सज्जनैः उत्तम आचारवृद्धैः शीलम् उत्तमशीलम् उत्तम आचारवृद्धैः न केवलं तत् ज्ञानवृद्धैः ज्ञानेन ज्येष्ठाः ये भवन्ति ते तैः सह सम्भाषणं करोति तेन किं भवति तस्यापि ज्ञानवर्धनं शीलवर्धनम् एतत् सर्वं भवति वयोवृद्धैश्च वयसा वृद्धैः तैः सज्जनैः सह सन्तोषेण संलापं करोति इति अर्थः बुद्धिमान् अत्र वाल्मीकेः भक्तिः अस्ति ते पुरुषोत्तमं वर्णयति एव तेषाम् अन्तमेव न भवति वाल्मीकि वा व्यासस्य वा भक्तिः तथा भवति कृष्णे वा रामे वा यतोहि अस्माकमपि आत्मस्वरूपमेव अत्र यत्र यत्र एव एतादृशवर्णनं भवति तत्र तत्र अस्माकमेव आत्मवर्णनम् अस्ति एतत् बुद्धिमान् भवन्तः जानन्ति बुद्धिमान् इत्युक्ते किम् मधुरभाषी मधुरभाषणं यस्य अस्ति सः मधुरभाषी पूर्वभाषी मृदुपूर्वभाषी इति अस्ति किल पूर्वमेव मधुरं वदति अनन्तरम् अन्यस्य परुषवचनं वक्तुमपि न आवश्यकं भवति इति कारणात् पूर्वभाषी प्रियं वदति वीर्यवान् भवन्तः जानन्ति अमिततेजा वीर्यवान् न च वीर्येण महता स्वेन विस्मितः इत्युक्ते स्वस्य वीर्यं दृष्ट्वा केचन गर्वं दर्पम् अहङ्कारं तत् भवति किल तथा न विस्मितः भवति इत्युक्ते किञ्चित् विनयं निभृतः इति भवति निभृतः किञ्चित् विनयम् एतादृश कारणात् स्वेन वीर्येण तथा न विस्मितः न दर्पः भवति अग्रे पश्यन्तु न च अनृतकतः अनृतम् इत्युक्ते असत्यम् असत्यं वदति वा न अनृतकतः श्रीरामः विद्वान् इत्युक्ते ज्ञानवान् वृद्धानां प्रतिपूजकः ज्येष्ठानां गत्वा पूजां करोति सर्वदा पूजयति आदरणं करोति अनुरक्तः प्रजाश्चापि अनुरज्यते अनुरागः अतीव प्रियं प्रजाभिः अनुरक्तः प्रजानां श्रीरामः अपि अतीव प्रियः श्रीरामस्य अपि प्रजाः सर्वाः अपि प्रियाः परस्परम् इति अर्थः अस्ति अनुरक्तः प्रजाश्चापि अनुरज्यते तान् जनान् अपि रामः अनुरज्यते प्रजाभिश्च सः रामः अनुरक्तः सानुक्रोशः अनुक्रोशः इत्युक्ते तस्य दया भूतेषु दया भवति किल तथा अनुक्रोशः इति अस्ति सानुक्रोशः अनुक्रोशेण सह तदेव दया सह प्रवर्तते जितक्रोधः क्रोधं कामक्रोधलोभ एतत्त्रयं नरकस्य द्वारं किल जितक्रोधः ब्राह्मणप्रतिपूजकः श्रेष्ठानां सर्वदा पूजाम् आदरणं करोति दीन अनुकम्पी अनुकम्पा इत्युक्ते दया करुणा भवति यत्र यत्र दीनजनाः भवन्ति तत्र दया अनुकम्पा एतत् सर्वं भवति धर्मज्ञः नित्यं प्रग्रहवान् शुचिः धर्मज्ञः नित्यं प्रग्रहवान् शुचिः प्रग्रहवान् इत्युक्ते यत्र यत्र प्रग्रहणं करणीयं भवति तत्र बलं वीर्यम् इति कारणात् यत्र यत्र प्रग्रहणम् इत्युक्ते ग्रहणं seize whether it is enemy or good opportunities
whatever it is, Pragranam is seizing those. He's very good at it. Pragranam ityukte, those capturing those, whether it is enemy, he is capable. Whether it is great things of great people, both ways he is capable of it. That is what Pragrahavan Shuchihi. Shuchihi, we studied this before, like some people are simple, no contamination in their face, like no anger, no dvesham for others, simplicity and priyam api, sarve api, sarvabhuteshu hitam chintayati chet tatra मुखकवलिकेषु विकारमपि न भवति किल, प्रशान्तं भवति, शुचि भवति, रुजुत्वं भवति, तदपि शुचिः इति वदति। कुलोचितमतिः इत्युक्ते इक्ष्वाकुकुल उत्तमोत्तमकुलः किल, तादृश उचितं यत् उचितं भवति तादृशमेव मतिः अपि तस्य तथैव भवति इति अस्य अर्थः। एकक्षणं भवन्तः एकवारं अस्तु अनुवर्तयामः। कुलोचितमतिः, कुलोचितमति इक्ष्वाकुकुल उचित यथा योग्यं मतिः तथा उत्तम विचारः, उत्तम चिन्तनम् इत्यादि। क्षात्रं स्वधर्मं बहु मन्यते। स्वधर्ममेव गीतायाः श्लोकमपि अस्ति किल, स्वधर्मे निधनं श्रेयः परधर्मो भयावहः इति अस्ति किल। स्वधर्मं पालनमेव अतीव उत्तमम् इति श्रेष्ठाः मन्यन्ते किल, तथैव क्षात्रं स्वधर्मं बहु मन्यते, तदेव उत्तमम् इति विश्वसिति सः रामः। मन्यते परया प्रीत्या महत् स्वर्गफलं ततः। एवं स्वधर्मं करोति चेत् अनन्तरं स्वर्गफलमपि तथैव भवति इति मन्यते, इत्युक्ते विश्वसिति तथा। श्रेयान् सधर्मो विगुणपरधर्मात् संश्रितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः इति अस्ति किल। अतः स्वधर्मं पालयति इति अर्थः। तथा एव स्वर्गफलम् अपि अनन्तरं महीयते इति अस्ति। न अश्रेयसि रतः इति अपरः गुणः, उत्तमगुणः एतदपि। श्रेयसि इत्युक्ते श्रेयस्कर कार्येषु, श्रेयस्कर चिन्तनेषु रतः तत्रैव सर्वदा भवति। अश्रेयस् इत्युक्ते वृथा कार्येषु, वृथा समयं केचन जनाः कुर्वन्ति किल, वृथा कार्येषु अनावश्यकं यत्र भवति तत्र श्रेयस्करं किमपि न भवति, तेषु कार्येषु ते रमन्ते किल, रतः भवन्ति किल। तथा न करोति श्रीरामः। न अश्रेयसि रतः, सर्वदा श्रेयस्कार्येषु एव रतः। यश्च न विरुद्ध कथारुचिः, केचन किं कुर्वन्ति, कथाः वदन्ति, असत्यं वदन्ति, विरुद्धं वदन्ति, एकम् अत्र प्रवर्तते अन्यत् वदन्ति। एवम् अनावश्यकं विरुद्धकथा रुचिः अस्ति वा, असत्यं वा विरुद्धकथा वचनेषु तस्य रुचिः अस्ति वा, तस्य इण्ट्रेस्ट् अस्ति वा इत्युक्ते नास्ति रामस्य इति उत्तमम् अस्ति तदपि। उत्तरोत्तरयुक्तीनां वक्ता वाचस्पतिर्यथा, उत्तरोत्तरयुक्तीनां वक्ता इत्युक्ते एकं वदति जनः, अनन्तरं किं वक्तव्यं बहु सम्यक् जानाति श्रीरामः इति अर्थः। पुनः किं वक्तव्यं, पुनः किं न वक्तव्यम्, आनन्द यथा जनयति अन्येषां जनानां तथा उत्तरोत्तरयुक्तीनां वक्ता। तथैव कोलाहलसमयेषु अपि उत्तरोत्तरयुक्ति केषाञ्चन जनानां भवति, इत्युक्ते किं झटिति ते सम्भाषणं कुर्वन्ति, परन्तु तत्रापि किं वक्तव्यं किं न वक्तव्यं, कियत् वक्तव्यम्, एतादृश ज्ञानम् अतीव वर्तते रामस्य। यथा वाचस्पतिः तथा वक्ता
उत्तमोत्तमवक्ता इति अस्ति। अरोगः, कदाचिदपि रोगः न भवति। अरोगः, आरोग्यमेव सर्वदा सः भवति। तरुणः, युवकः, तरुणः इत्युक्ते युवकः। वाग्मी इत्युक्ते उत्तमवक्ता, वाग्मी। वपुष्मान् इत्युक्ते देहकान्तिः भवति तस्य। वपुः, वपुः इत्युक्ते देहः, शरीरं, शरीरकान्तिमान्, शरीरकान्तिः भवति तस्य। देशकालवित्, देश इत्युक्ते स्थानं, स्थानं ज्ञानं भवति। स्थाने किं किं कस्मिन् स्थले वर्तितव्यं, कस्मिन् न वर्तितव्यम् इति स्थानज्ञानम् अतीव अस्ति। कालवित्, कस्मिन् काले किं कर्तव्यं, कस्मिन् काले किं न कर्तव्यं, कस्मिन् देशे किं कर्तव्यं, कस्मिन् देशे किं न कर्तव्यम्, एवं देशकालवित्। लोके पुरुषसारं जानाति इत्युक्ते जनानां सारं, एकैकस्य पुरुषस्य जनस्य सारम् इत्युक्ते तेषां गुणसारं वा अथवा ज्ञानसारं वा इति सर्वं सः झटिति जानाति। अतः ज्ञः, सारज्ञः। साधुः एकविनिर्मितः, एवम् एतादृशगुणाः सन्ति चेत् लोके, यथा सत्पुरुषः लोके विनिर्मितः भवति, यदि वयं सत्पुरुषं निर्माणं कुर्मः, सः एव श्रीरामः इति अस्ति। साधुः एक विनिर्मितः, अस्माकम् अन्तरङ्गे अस्माकम् आत्मा एव एतत् सर्वं। यदि उत्तमपुरुषः पुरुषस्य निर्माणं भवति, तदेव अस्माकम् अन्तरात्मा इति। साधुरेक विनिर्मितः, स तु रामः श्रेष्ठैः गुणैः युक्तः। कथं युक्तः, कीदृशैः गुणैः युक्तः, श्रेष्ठैः गुणैः युक्तः? प्रजानां पार्थिवात्मजः, प्रजानां पार्थिवात्मज इति दशरथपुत्रः। बहिश्चरः इव प्राणः, बभूवः गुणतः प्रियः। यथा जीवानां प्राणः भवति रामः, तथैव गुणतः प्रियः भवति। इत्युक्ते अस्माकं प्राणः प्रियः खलु, अन्तरङ्गे भवति किल। एषः रामः कथं भवति चेत्, यथा प्राणः बहिः भवति, अस्माकं प्राणः यथा प्रियः भवति, तथैव रामः अतीव प्रियः। किमर्थम् इत्युक्ते तथा गुणाः तस्य सन्ति, श्रेष्ठाः गुणाः सन्ति तस्य इति, गुणतः प्रियः। सर्वविद्याव्रतस्नातः, सर्वविद्यानां ग्राड्युयेशन् प्राप्नोति। याः विद्याः भवन्ति, तासां विद्यानां सः ग्राड्युयेशन् प्राप्नोति इत्युक्ते अतीव निष्णाता, कौशल्यं प्राप्नोति सर्वासु विद्यासु। यथावत् साङ्गवेदवित्, वेदज्ञानं साङ्गवेदवित्, साङ्गोपाङ्गवेदज्ञानमपि तस्य अस्ति। न केवलं तत्, इष्वस्त्रे, बाणधनुष्, तेषु अपि तस्य कौशल्यं वर्तते। एवं दशरथस्य श्रेष्ठः बभूव, पितुः श्रेष्ठः भवति, भरताग्रजः। भरताग्रजः इत्युक्ते श्रीरामः। कल्याणाभिजनः, कल्याण अभिजनः इत्युक्ते कल्याणगुणान् प्राप्य जननं प्राप्नोति इति सः। साधुरदीनः, साधुः इत्युक्ते सत्पुरुषः, सद्गुणवान्। अदीनः इत्युक्ते सर्वदा मोटिवेटेड्, सेल्फ मोटिवेटेड् सर्वदा। अदीनः इत्युक्ते कान्स्टेंट्ली सेल्फ मोटिवेटेड्। सत्यवाक् रुजुः, सत्यवाक् सत्यवच पालकः। रुजुः, यथा अर्जुनः स्ट्रेट् फॉर्वर्ड, कुटिलत्वं नास्ति, शुचिः अस्ति, सर्वदा हितं चिन्तयति चेत्, द्वेषं नास्ति चेत् रुजुः भवति किल। वचः वा चिन्तनं वा सर्वं रुजुः भवति। वृद्धैः अभिविनीतश्च, वृद्धैः सम्यक् शिक्षितः सः,
वृद्धैः सह कालं यापयति किल, अतः ते सर्वे अपि शिक्षां ददति रामाय। एवं सः किं भवति, अभिविनीतः भवति तैः द्विजैः धर्मार्थदर्शिभिः, उत्तम ब्राह्मणैः धर्मार्थ ज्ञानं येषां भवति तैः धर्मार्थज्ञैः धर्मार्थदर्शिभिः सर्वदा सम्यक् शिक्षितः श्रीरामः अभिविनीतः धर्मकामार्थतत्त्वज्ञः, धर्मार्थकाम सारं तत्त्वं जानाति श्रीरामः। स्मृतिमान्, स्मरणशक्तिः अस्ति, प्रतिभा अपि अस्ति तस्य, अतः प्रतिभानवान्। प्रतिभा इत्युक्ते तस्य कौशल्यं, विशारदः सः इति प्रतिभानवान्। लौकिके समयाचारे कृतकल्पः विशारदः। लौकिके इत्युक्ते व्यवहारे समयाचारः। समयाचारः इत्युक्ते अर्थद्वयमस्ति। समयः इत्युक्ते one of the meaning is time, समयः. Another meaning is contracts and agreements are also samayah. When two people are agreed upon something, like tomorrow I'll give you a job, if somebody says, and tomorrow that person comes and they don't give a job, how sad that person will be. So that is called samayah, means you agreed upon doing something, and if you don't follow that, contracts also same thing. So samayacharah ityukte yat yat agreed upon bhavati, tat he does it. Also samayachara, other thing is kasmin samaye kim acharanam तदपि ज्ञानम्। एवं लौकिके समयाचारः, समयाचारे सः विशारदः। विशारदः अपि कृतकल्पः अपि, इत्युक्ते यत् यत् कल्पनीयं भवति, यत् यत् करणीयं भवति, कृतं तत् यथा भवति तथा समयाचारे कृतकल्पः विशारदः इति। निभृतः इत्युक्ते दर्पः, अहङ्कारः तत्सर्वं बहिः न प्रदर्शयति, किञ्चित् विनम्रतया तिष्ठति, तदेव निभृतः इति अर्थः। संवृताकारः इत्युक्ते सर्वदा अहं श्रेष्ठः इति कूर्दनं न करोति किल। देहकान्तिः अपि अस्ति चेत् अपि संवृताकारः भवति, इत्युक्ते सामान्यजनः इव तिष्ठति, संवृताकारः। गुप्तमन्त्रः सहायवान्, सर्वदा मन्त्रिभिः सह रहस्यं यत् यत् चिन्तनीयं भवति तत्र सहायं करोति सर्वदा, तथा यत् यत् रहस्यं स्थापनीयं भवति तत् तत् रहस्यं स्थापयति अपि। अमोघक्रोधहर्षश्च इत्युक्ते तस्य क्रोधः वा हर्षः वा करोति चेत् तत्र तस्य प्रयोजनं भवति, क्रोधस्य प्रयोजनं भवति, वृथा क्रोधः न भवति। हर्षः अस्ति चेत् प्रयोजनं भवति, तत्र अन्यस्य आनन्दवर्धनं वा किमपि प्रयोजनं भवति। अतः कदापि अमोघं व्यर्थं न भवति, तस्य क्रोधः वा हर्षः वा व्यर्थः कदापि न भवति। अतः अमोघक्रोधहर्षश्च। त्यागसंयमकालवित्, संयम इत्युक्ते संयम, यन्त्रितः तत् अस्ति किल। त्यागसमये कियत् त्यागं करणीयं कदा न करणीयं तादृशज्ञानं भवति। त्यागं कदा करणीयं कदा न करणीयं, संयमः इत्युक्ते तदेव अस्ति। कस्मिन् काले त्यागः करणीयः, कस्मिन् काले त्यागः न करणीयः, तत् ज्ञानम् अपि अस्ति कारणात् त्यागसंयमकालवित्। वित् इत्युक्ते ज्ञानी, ज्ञ, कालज्ञः, त्यागसंयमकालज्ञः और त्यागसंयमकालवित्। So that is a great quality also. दृढ़ भक्ति,
Bhaktihi Druda Yasya Saha Druda Bhaktihi Saha. Sthira Prajnaha. Bhagavad Gita obviously Sthita Prajnaha. So it's another great quality. So each of this is like an awesome quality. So writing this, Valmiki and Vyasa, they revel in this. And if you understand the depths of this, we also will enjoy this a lot. And if you really understand this, this is like a meditation for us also, like how when we meditate on our own Atma, these are all helpful in the long run. Even for our change also, for our own change, these are great. Na asat grahi, never clings to asat, anrutam, na svikaroti. So like that's very difficult. Because a lot of people, when they see mirage, they think, oh, I get water there, and they go there and they don't see the water and they become sad. So that's what everyday people do this. They hold on to something that is useless, something that is unstable. And then after a while, they think, oh my God, why was I holding on to this so long? And now I'm so sad. So this happens to a lot of people on a daily basis. And for great people like Rama, that doesn't happen because he knows what is Sat, what is Asat. Nasato vidyate bhavo, na bhavo vidyate sataha. Ubhayoropi dushtontaha, tanayo tattvadarshibhihi. That Bhagavad Gita shloka is there, no? 16th shloka, second chapter. There Asat is there. Sat asatoho jnanam न्यायशास्त्रे अपि तत् भवति कथं सत् ज्ञानं भवति अतः न असत् ग्राही असत् ग्राही न भवति इत्युक्ते असत् कदापि ग्रहणं न करोति इति अर्थः अस्ति न असत् ग्राही न दुर्वचः दुर्वचनं वदति वा इत्युक्ते न तथा दुर्वचनं परुषं तथा न वदति अनावश्यकं किल तत् न वदति निस्तन्द्रिः इत्युक्ते अलसः न not lazy nistandri apramattaha apramattaha constant vigilant. So that is the quality of a great leader. Kings always are like constant vigilance, they don't miss a thing. So that's apramattaha. Swadosha paradosha vit. Again vit means jnanam yasya asti. This can also be said as swadosha paradosha jnaha. Both are same. Swadosham paradosham sarvada janati. अथ एव क्षमागुणं भवति आदरणं भवति एवं शास्त्रज्ञः सो शास्त्रे ज्ञानम् अस्ति इति कारणात् शास्त्रज्ञः so you can also say शास्त्रवित् that also is correct शास्त्रज्ञः शास्त्रवित् both are correct कृतज्ञः कृतज्ञ भावम् अपि अस्ति किं करणीयं किं न करणीयम् इति ज्ञानमपि कृतज्ञः उभयमपि पुरुषान्तरकोविदः इत्युक्ते Kasya Purushasya Kim Vaishishtyam, strengths of each individual. What is the different strengths of each of these team members? What is the difference between each? So that knowledge is also there. Purusha Antara. Antara itukte Bedaha, Kovidaha, itukte Visharadaha, Jnanavan, Kushalaha, Kovida. Yaha Pragraha Anugraha. Pragraha Anugraha Yoho प्रग्रहानुग्रहो योर्यथा न्यायं विचक्षणः प्रग्रह अनुग्रहः इत्युक्ते प्रग्रहः इत्युक्ते capture and punish certain individuals. Anugraha ityukte grace and protection. So punishment and protection.
That is called pragraha anugraha. So that is very difficult to know, right? When to punish, when to reward. That division of decent line of division between the two, only great leaders can understand that. Yatha nyayam, as appropriate. Yatha uchitam, yatha nyayam. Vichakshanah ityukte tadrisha vivekah asti tasya. विचक्षण ज्ञानम अस्ति एवं यह प्रग्रह अनुग्रहयोः यथा ज्ञानं विचक्षणः तस्य सः रामः विचक्षणः प्रग्रह अनुग्रहयोः यथा न्यायं विचक्षणः अस्ति सः एव विचक्षणः सः एव रामः सत् संग्रह अनुग्रहणे सत्संग्रहः अनुग्रहणे अपि स्थानवित् निग्रहस्य च सत्संग्रहः तस्यापि अनुग्रहणे अपि इत्युक्ते सत्पुरुषाणां सङ्ग्रहः यत्र भवति तेषाम् अनुग्रहणम् अपि तेषां प्रोटेक्षन् वा अथवा अनुग्रहणं तत् सर्वं स्थानवित् अपि स्थानं देशकालवित् स्थानवित् निग्रहः निग्रहस्य स्थानवित् निग्रहस्य when to capture that knowledge is what instances to capture, when not to capture. That also is he knows that. Sthanavit nigrahasya cha ayakarmani upayajnaha. Ayakarmani vyayakarmani iti, there are two types. Ayakarmani is in when you have more bank account, you are good at ayakarmani. When you are spending only, then it is vyayakarmani. So that is aya vyaya. Aya is what do you call it when the bank account increases more and more? So earning. That's all. Earning is the word I was trying to say. So how to earn? What is the ways of vruddhi? Like how to development and earning. That strategies, he knows those strategies very well. Aya karmani upayajnaha sandrushta vyayakarmavit samyak pashyati. Kim pashyati? Vyayakarma. What to spend, where to spend, how spending will multiply the earnings. That knowledge is very much in Rama. Sandrushta vyayakarma with is again jnanavan. Vyayakarmagnaha. Shraishtyam cha astra samuheshu prapto vyamishrakeshu cha. So in other books it is Shastra Samoheshu is there in other books. So he has this knowledge of Shastra or Astra, whatever that is. Samoheshu, when you combine as a group, he understands those. Vyamishrakeshu api, when they are mixed up, when 2 or 3 things are mixed up, he has knowledge in each of them, that is there. But when some things are mixed up, he can clearly see the relation between each other, how they are related when they are mixed up. So that clarity is there always. Samuheshu is when they're combined, he has knowledge of the combined strength. When he sees the variety, he understands the relationship between each of those individual entities. So that is where he is Shraishtyam Praptaha. He obtained the excellence in understanding those differences. Shraishtyam Praptaha
समूहेषु व्यामिश्रकेषु च shastram va astram va, whatever that specialty is. So he can clearly see if it is single entity, he can see how the group of those single entity is strong. And if he sees the variety of entities, he quickly sees what is the relationship between these entities, between each other. So that is what is Shrashtyam Praptaha Chasta Samuheshu Vyamishrakeshu Arthadharmau cha Sangruhya Sukatantraha na cha alasaha. Na alasaha is na atandri, so not lazy at all. Arthadharmau cha Sangruhya. It's constantly dharmartha. Only he cares about mostly. Dharmartha is important. Sangruhya. Sukatantraha. From there only how to obtain happiness. Strategies to obtain happiness through artha and dharma. So that is what is artha dharmo cha sangruhya sukatantraha nacha alasaha vaiharikanam shilpanam vijnatartha vibhagavit. Vibhagavit. Vaiharikanam itukte mano manasaha vinodam bhavati kila viharash iti tada manasaha vinodam yat Sangita, Vidya, Shilpa, Itadrisha, arts and crafts, arts iti bhavati kila vaiharikanam shilpanam vijnatartha vibhagavit. So he also has great knowledge in the arts like Sangita, Vidya, singing and all that. Vijnata itukte he has a great knowledge of that. Artha vibhagavit itukte dhanasya artha itukte dhanaha. Dhanasya vibhagam katam karaniyam iti tatra jnanam samyak asti tasya atha artha vibhaga vit jnanaman. Arohe viniye chaiva yuktaha varana vajinam. Varana ityukte gajaha. Vaji ityukte ashvaha. Ashva gaja arohanam katham krutva gamanam tat samyak janati. Punaha avarohanam krutva tesham bandhanam tadeva vinayam. Vinayam chaiva. Gaja ashwanam arohanam gamanam janati tesham sangrahanam bandhanam api saha janati. Arohi viniye chaiva yuktaha varana vajinam dhanurveda vidam shreshtaha loke atiratha sammataha. Dhanurveda vit itukte dhanurvede jnanam. Dhanurveda tesham shreshtaha. Dhanurveda vidam shreshtaha. So for with Dhanurveda with Shashti Vibhakti Bahuvachanam is Dhanurveda Vidam. Tesham Sarvesham api Kaha Shreshtaha Ramaha. Loke Atirata Sammataha. Yukta Viraha. Atirata Sammata Viraha. Abhiyata Praharta cha Senanaya Visharadaha. Abhiyata Praharta. He strikes, he attacks. Sena Naya Visharadaha. Sena Naya Visharadaha. Sena Napi Katham Nayati. Sena Adhyaksham Bhutva Katham Karyam Karaniyam Tatrapi Kaushalyam Asti Tasya Visharada. Apradrushyascha. Apradrushyascha itukte Yada Abhigachati Yada Praharati Shatrun Yada Sena Nitva Yuddham Karoti Ramaha Tada Pradrushyati is a word that is used. Pradrushyati means what? Shatrun prati abhigacchati praharati senan nayati tatra jayam prapnoti iti pradrushyati. Parantu अन्ये शत्रवः रामं प्रदृश्यन्ति वा इत्युक्ते न शक्नुवन्ति. अतः रामः अप्रदृश्यः इति अस्ति.
स्पष्टं वा? किञ्चित् कष्टमेतत् वर्णयितुम्। अतः रामः युद्धे सङ्ग्रामे अप्रदृश्यः, इत्युक्ते कश्चित् आगत्य रामं प्रति प्रहर्तुं न शक्नोति, अभिगन्तुं न शक्नोति, अस्त्रं स्वीकृत्य युद्धं कर्तुं न शक्नोति कश्चित्, अतः प्रदृश्यश्च युद्धे। क्रुद्धैरपि सुरासुरैः, देवाः अपि असुराः अपि क्रोधं प्राप्य रामं प्रहर्तुं न शक्नुवन्ति। एतदेव अप्रदृश्यः रामः कैश्चिदपि। पुनः रामः अनसूयः, द्वेषं न करोति, जितक्रोधः, क्रोधः जितः येन सह जितक्रोधः, न दृप्तः, गर्वम् अहङ्कारं न भवति, न च मत्सरी, मात्सर्यभावं न भवति। इत्युक्ते अन्येषां न्यूनभावम् अहमेव उत्तमः इति तादृशभावं मात्सर्यभावं तत् न भवति। न अवज्ञेयश्च, न अवज्ञेयः, न अवजानाति, न अपमानं करोति, भूतानाम् अपमानं न करोति, न च कालवशानुगः, इत्युक्ते तं वशं कर्तुं कालः अपि तं वशं कर्तुं न शक्नोति इति अर्थः। एवम् उत्तमोत्तमगुणाः सन्ति किल एते सर्वे। एवं श्रेष्ठैः गुणैः युक्तः प्रजानां पार्थिवात्मजः सम्मतः त्रिषु लोकेषु वसुधायाः क्षमागुणैः बुद्ध्या बृहस्पतेः तुल्यः वीर्ये चापि शचीपतेः तथा सर्वप्रजाकान्तैः प्रीतिसञ्जनैः पितुः। अत्र पश्यतु, एवं श्रेष्ठैः गुणैः युक्तः प्रजानां दशरथपुत्रः रामः त्रिषु लोकेषु अपि सम्मतः अस्ति। त्रिषु लोकेषु अपि सर्वे अपि अङ्गीकुर्वन्ति, आहा, सम्मानयन्ति, अङ्गीकुर्वन्ति त्रिषु लोकेषु अपि। इदानीं तुल्यः, कस्य तुल्यः रामः? यदा क्षमागुणैः कस्याः तुल्यः इत्युक्ते भूम्याः तुल्यः। यथा भूमिः क्षमागुणम् अतीव वर्तते भूम्याः, तथैव क्षमागुणैः वसुधायाः तुल्यः श्रीरामः। वसुधायाः तुल्यः कैः गुणैः? क्षमागुणैः। इदानीं बृहस्पतेः तुल्यः कया इत्युक्ते बुद्ध्या। बुद्ध्या बृहस्पतेः तुल्यः अस्ति। बुद्ध्याः कस्य तुल्यः अस्ति इत्युक्ते बृहस्पतेः तुल्यः अस्ति। वीर्ये, बलवीर्ये कस्य तुल्यः अस्ति? तुल्यः इत्युक्ते इन्द्रस्य तुल्यः अस्ति। शचीपतिः इत्युक्ते इन्द्रः। इन्द्रस्य तुल्यः वीर्ये चापि शचीपतेः। एवं श्लोकम् अन्वयः एवं भवति। सम्मतस्त्रिषु लोकेषु वसुधायाः क्षमागुणैः बुद्ध्या बृहस्पतेर्तुल्यः वीर्ये चापि शचीपतेः। तथा सर्वप्रजाकान्तैः प्रीतिसञ्जननैः पितुः। प्रजाकान्तः, सर्वाः प्रजाः अपि रामम् अतीव इच्छन्ति। सर्वप्रजाकान्तैः, अस्माकम् आत्मानं वयम् अतीव इच्छामः, अत एव सर्वं यत् यत् प्रियं भवति अस्माकं तत् तत् कुर्मः। प्रीतिसञ्जननैः पितुः, सर्वदा प्रीतिं जनयति। अस्माकमपि कः अतीव प्रीतिं जनयति इत्युक्ते अस्माकम् आत्मा एव सञ्जनयति,
प्रीतिम् अतीव सञ्जनयति कार्येषु वा दिने वा इन्द्रिय दर्शनेषु वा कुत्रापि एवं गुणैः विरोचते शोभते गुणैः शोभते रामः कथं शोभते इत्युक्ते यथा दीप्तः सूर्यः इव अंशुभिः अंशुभिः इत्युक्ते किरणैः यथा सूर्यः दीप्तः किरणैः शोभते विरोचते लिट् विरोचते लिट् विरुरुचे तम एवं वृत्तसम्पन्नम् अप्रदृश्य पराक्रमम् अप्रदृश्यं भवन्तः जानन्ति प्रहर्तुं न शक्नुवन्ति शत्रवः अप्रदृश्य पराक्रमं तादृश पराक्रमम् अस्ति रामस्य एवं वृत्तसम्पन्नम् अतीव शीलसम्पन्नं लोकनाथ उपमं लोकसेव नाथ ब्रह्मा यथा तथा तादृश समं नाथम् अकामयत मेदिनी भूमिः अपि तमेव नाथ तमेव नाथम् इत्युक्ते रामः विष्णुः सः एव मम नाथः भवतु इति मेदिनी अपि इच्छति कामयते मेदिनी अपि अकामयत एतैस्तु बहुभिः युक्तं गुणैः कीदृशैः गुणैः अनुपमैः unparalleled great qualities अनुपमैः सुतं दृष्ट्वा रामं दृष्ट्वा दशरथः राजा चक्रे करोति चिन्तां परन्तपः चिन्तां करोति किं चिन्तां करोति राजा दशरथः परन्तपः अथ राज्ञः बभूव एव वृद्धस्य चिरजीविनः बहु इदानीं वृद्धः किल दशरथः चिरकालं जीवति किल अतः चिरजीविनः वृद्धस्य प्रीतिः एषा कथं रामः राजा स्यात् मयि जीवति so this is the important shloka for this chapter सः किं चिन्तां करोति वृद्धस्य राज्ञः बभूव चिरजीविनः प्रीतिः एषा प्रीतिः भवति दिस् इस् द अतीव प्रियम् एतत् चिन्तयति किं तत् कथं रामः राजा स्यात् मयि जीवति दिस् इस् द इम्पोर्टेण्ट् सेण्टेन्स् कथं रामः राजा अभिषिक्तः राजा भविष्यति भवति स्यात् मयि जीवति इत्युक्ते यदा अहं जीवन् अस्मि तदा एव रामः इत्युक्ते अहं द्रष्टुम् इच्छामि रामः यदा राजा भवति तदा अहं द्रष्टुम् इच्छामि मम आनन्दः भवति इति चिन्तयति एषा हि अस्य परा प्रीतिः हृदि सम्परिवर्तते एषा एव अतीव प्रीतिः हृदि तस्य हृदये बहुवारम् एतदेव चिन्तनं करोति बहुवारम् अतः सम्परिवर्तते बहुवारं परिवर्तते सम्पूर्णं हृदयम् एतेन चिन्तनेन अभिप्लुतः भवति सम्परिवर्तते इति अस्ति किं तत् एषा प्रीतिः किं तत् एषा प्रीतिः सम्परिवर्तते हृदये सर्वदा एतत् भवन्तः वदन्ति एतत् वदति न श्रूयते विवेक भवान् वदति कदा नाम सुतं द्रक्ष्यामि कदा नामं सुतं द्रक्ष्यामि अभिषिक्तमहं स्वयं सम्यक् पूर्वं कथं रामः राजा स्यात् मयि जीवति इति चिन्तयति इदानीं कदा नाम सुतं द्रक्ष्यामि
अभिषिक्तम् अहम् अभिषिक्तम् इत्युक्ते अभिषिक्तः इत्युक्ते राजा राजानम् अभिषिक्तः राजा अहं कदा सुतं प्रियं द्रक्ष्यामि कदा नाम इत्युक्ते अहं न जानामि कदा इति कदा नाम इत्युक्ते शीघ्रमेव द्रष्टुम् इच्छामि इति कब मैं वैसा देखूंगा एतादृश लालप्यं मनः भवति तस्य वृद्धिकामः हि लोकस्य सर्वभूतानुकम्पकः सर्वदा लोकस्य वृद्धिं यः चिन्तयति सर्वभूतानुकम्पकः यः भवति सः एव रामः मत्तः प्रियतरः भवति लोके पर्जन्य एव वृष्टिमान् यथा मेघः वृष्टिमान् भवति तदा लोके प्रियतरः भवति किल मेघः अतः मत्तः दशरथात् अपि प्रियतरः रामः यम यम शक्रसमः यथा यमः यथा इन्द्रः तथा समानं वीर्ये बलवीर्ये समः भवति तुल्यः समः वीर्ये कस्य तुल्यः यमशक्रस्य तुल्यः यमस्य तुल्यः शक्रस्य तुल्यः मतिः मतौ कस्य तुल्यः बृहस्पतेः तुल्यः बृहस्पतिसमः मतौ धृत्यां कस्य समः कस्य तुल्यः पर्वतस्य तुल्यः महीधरः इत्युक्ते पर्वतः महीधरसमः धृत्यां मत्तश्च गुणवत्तरः मत्तः अपि अतीव अधिकं गुणाः सन्ति रामस्य महीम् अहम् इमां कृत्स्नाम् अधितिष्ठन्तं पुत्रम् अनेन वयसा दृष्ट्वा यथा स्वर्गम् आप्नुयाम् कृत्स्नां भूमिम् अधितिष्ठन्तं पुत्रं दृष्ट्वा अहं स्वर्गं गच्छामि तद् दृष्ट्वा आनन्दं प्राप्य इदानीं वृद्धः अस्मि अनेन वयसा इदानीम् अहं मर्तुम् इच्छामि स्वर्गं गमिष्यामि दृष्ट्वा पुत्रम् इति चिन्तयति इत्युक्ते मरणात् पूर्वम् अन्तिम इच्छा किम् इति चेत् रामस्य अभिषेकः एव इति दशरथस्य भावः अत्र इति एवं विविधैः तैः अन्य पार्थिव दुर्लभैः शिष्टैः अपरिमेयैश्च लोके लोकोत्तमैः गुणैः तं समीक्ष्य तदा राजा युक्तं समुदितैः गुणैः निश्चित्य सचिवैः सार्धं यौवराज्यम् अमन्यत यौवराज्य अभिषेकाय सः मन्यते इदानीं कालः इति मन्यते सचिवैः निश्चित्य तैः सार्धं दिव्य अंतरिक्षे भूमौ तदा किम् अभवत् घोरम् उत्पातजं भयम् omen bad omens were heard sanchachakshe what did they indicate sanchachakshe is indicated sanchakshate atha medhavi sharire cha atmano jaram so it's an indication of something like his तस्य वृद्ध मरणम् इत्यादि सर्वं तस्य भयं भवति तत् चिन्तयित्वा पूर्णचन्द्राननस्य रामस्य अत शोक अपनुदम् आत्मनः लोके रामस्य बुबुधे संप्रियत्वं महात्मनः इदानीं बुबुधे इत्युक्ते स जानाति किं जानाति आत्मनः शोक अपनुदम् how can the agony of the heart goes away and also loke sampriyatvam what is the most best and desirable thing for all the people they both are same that is ramasya abhishekah purna chandrananasya atha ramasya mahatmanah what is the best for me and the lokam he figured it out bubude means he figured it out that means he has to quickly do the abhishekam आत्मनश्च प्रजानां च श्रेयसे च प्रियेण च प्राप्ते काले च धर्मात्मा भक्त्या त्वरितवान्
Nrupaha. So he was hurrying up to do the things required to make Abhishekam. What he does was Nana Nagara Vastavyan Nivasin ये निवसन्ति नाना नगरेषु तान् सर्वान् पृथक् जानपदान् अपि समानिनाय इत्युक्ते समानयति आनयति सर्वान् आनयित्वा मेदिन्यां भूम्यां प्रधानान् most important kings of all the on the earth पृथ्वीपतिः तान् वेश्मनानाभरणैर्यथार्हं प्रपूजितवान् ददर्श अलङ्कृतो राजा प्रजापतिरिव प्रजाः. He gave them place to stay, Veshman, Abharanaihi, and also he gave them Abharanas, means he Satkaram karoti sarvesham. Natu cake. So in the hurry, what he did was, he did not invite Kekaya Raja and Janaka because he thought Tvaraya chan anaya masa paschatau shrosyateha priyam. They will understand later this great news of Rama's Abhishekam. This is what he thinks. So Natu Kekaya Rajanam Janakam va Naradipaha anayati sma Tvaraya anyan sarvan anaya masa paschat tau shrosyataha priyam. Anantaram they will get to know iti krutva. Atha upavishte nrupatau tasmin parapurardane tataha pravishu. When he was seated, Dasharatha yada upaveshanam karoti nrupatihi tasmin parapurardane shatru pura mardane itukte the great warrior Dasharatha tataha pravishanti sheshaha rajanaha लोकसम्मताः सर्वे राजानः ये आनयन् ये आह्वानं प्राप्तवन्तः ते सर्वे आगतवन्तः अतः राजविस्तीर्णेषु विविधेषु आसनेषु च. So in the Rajya Sabha there were many asanas spread out. राजवितीर्णेषु विविधेषु आसनेषु च राजानम् एव अभिमुखाः निषेधुः नियतान् रूपाः. There were so many seatings there, but they all sat looking towards Dasharatha. Then what happens? It will be like sun's rays, no? Everybody is around him and everybody is looking at him. Sa labdhamanaihi vinayanvitaihi nrupaihi puralayaihi janapadaischa manavaihi upopavishhtaihi nrupatihi vrutaha babau sahasrachakshuh bhagavan iva amaraihi. Bhagavan sahasrachakshuh amaraihi. So yada indraha sarvesham devanam yatha paritaha bhati yatha suryah kiranaihi prakashate tata babhau itukte bhati prabhatasya bhavati iti artha. Evam agre Dasharatah tan sarvan ye atra agachanti nrupan tan sarvan kim vadati agre iti dvitiya sarga bhavati. तत्वयम् अग्रिमवर्गे पठिष्यामः. तावत्पर्यन्तं मङ्गलश्लोकः. ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ॐ शान्तिः शान्तिः शान्ति शान्तिः. हरि ओम्. हरि ओम्. धन्यवादः. धन्यवादः महोदय. धन्यवादः. नमस्ते.